अथ नवग्रहपीडाहरस्तोत्रम्। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः। रोहिणीसुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः। भूमिपुत्रो महातेजा जगतां भयकृत्सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपजगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्रे विशालक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्रे गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणञ्च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालक्षः शिवप्रियः मन्दचारप्रसन्नात्मा पीडां हरतु मे शनिः। महाशीरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनूश्चोर्दकेशश्च पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः उत्पातरूपजगतां पीडां हरतु मे शिखिः। इति नवग्रहपीडाहरस्तोत्रं सम्पूर्णम्।